संजानाना उपासते। ॐ शांति शांति शांति। अहं डॉक्टर प्रियंका साम्प्रतं जम्मू विश्वविद्यालये संस्कृतविभागे कार्यरता अस्मि। वाराणसीतः सम्पाद्य विद्यार्थं वेदे व्याकरणे काव्ये दर्शने लेखनी वर्तते। साम्प्रतं मम शोधपत्रस्य विषयः वर्तते वेदेषु काव्यतत्त्वानि। वेदेषु काव्यतत्त्वानि तत्त्वानि भवतु तत्त्वानि तत्त्वानि वेदेषु प्रतिपादितानि काव्यतत्त्वानि। परमार्थकाः चत्वारो वेदाः सर्वविधज्ञानविज्ञानानाम् आधारभूताः सन्ति। वेदेष्वेव मूलरूपेण सर्वाः विद्याः सूत्ररूपेण निगदिताः सन्ति। अस्मिन् शोधपत्रे वेदेषु प्रतिपादितानि काव्यतत्त्वानि बीजरूपेण निहितानि वर्तन्ते। तान्येव संक्षेपेण प्रस्तुष्यते। सर्गादौ स्वयंभुव परमात्मना मानवकल्याणाय नित्या वेदवाणी उत्सृष्टा। यथोक्तं महर्षिवेदव्यासेन अनादिनिधना नित्या वागुत्सृष्टा स्वयंभुवा आदौ वेदमयी वेद्या यतः सर्वाः प्रवृत्तयः। चतुर्षु वेदेषु काव्यं कविः कविना काव्या इत्यादयः नैके शब्दाः मन्त्रेषु पदे पदे दरीदृश्यन्ते। तत्रेदं गार्ग्येन वक्तुं शक्यते यत् ईश्वरस्येयं शब्दात्मिका शक्तिः या खलु वेदरूपेण मानवीयवाक्षु प्रविष्टा। यतः सर्वाः शब्दाः शक्तयः प्रसिद्धाः सा वेदवाणी ईश्वरस्य प्रथमकाव्यरचना। सा वेदकाव्यधारा अजरा अमरा अविच्छिन्ना नित्या वर्तते। प्रसङ्गेऽस्मिन् अथर्ववेदीयोऽयं मन्त्रः द्रष्टव्यः यत्र उल्लिखितः अन्तिसन्तं न जहाति अन्तिसन्तं न पश्यति एवस्य पश्य काव्यं न ममार न जीवति। प्रसङ्गमिदं ऋग्वेदीयोऽयं मन्त्रः द्विधा प्रमाणयति यथा देवस्य पश्य काव्यं महित्वाद्य ममार संज्ञक समानम्। देवस्य काव्यं यथा पूर्वमासीत् तथैव अस्मिन्नपि सर्वे वर्तते। वेदेषु कवि इति शब्देन प्रान्तद्रष्टुः परमात्मनः वर्णनं विद्यते। मन्त्रेष्वेव प्रोच्यते कवयः सन्ति वेदसः। अत्र सकलविद्याधाता विधाता परमात्मा एव कवयः इति पदेन प्रोच्यते। विषयेऽस्मिन् आचार्यास्त्वपि प्रभृति कविः क्रान्तदर्शनो भवति मेधावी कविः भवति। अयं कविशब्दः निघण्टौ वैदिकशब्दकोशे मेधावी नामसु उल्लिखितः दरीदृश्यते। तत्र निरुक्ताचार्यः मेधावी कविः इति मुक्तकण्ठं ब्रवीति। कविः क्रान्तद्रष्टा भवति अर्थात् अतिक्रम्य द्रष्टुं शीलवान् भवति। अतः मूलतः स एव कविः इति पदेन विज्ञायते। ध्वन्यालोककारेण कविकर्म भगवता सर्वप्रथमं प्रोक्तं काव्यसंसारस्रष्टा कविरेव स एव प्रजापतिः। अपारे काव्यसंसारे कविरेव प्रजापतिः। यथा रोचते विश्वं तद्वेदं परिवर्तते। एवमेव क्रमनियमरूपेण शास्त्रावगाहनप्रसङ्गे काव्यप्रकाशमपि दृष्टिपथम् आयाति। तत्रापि इदं द्रष्टुं शक्यते। तत्र रुचिकरा उत्कृष्टतरा च प्रतिभाति यथोक्तं नियतीकृतनियमरहितां गादयितमयी अनन्यपरतन्त्रां नवरसरुचिरां निर्मितिमादनति भारती कवये जयति। कवये भारती जयति। काव्ये हृदयपक्षस्यैव माहात्म्यं भवति। हृदयपक्षस्य परिस्थितिजन्या हृदयतन्त्रझञ्झटिः एव लौकिककवितारूपेण प्रस्फुटति। पश्यन्तु तावत् रामायणकर्तुः योगदर्शनजननी हृदयसंवेदनोद्भूतं शोकमयमिदम् आदिं श्लोकं येन लौकिककाव्यधारा जगति प्रसृता प्रचलिता। तत्र
कविः वाल्मीकि वर्णयति मानिषादप्रतिष्ठां गमगमं शाश्वती समा यत्रौच मिथुनादेकम् अवधीः गमं सा हृदयवेदना अकस्मादेव महर्षि वाल्मीकेन मुखात् उद्भूता। तदनन्तरं लौकिककाव्यसृष्टिः परम्परया जगति प्रसिद्धा। ब्रह्मा की सृष्टि में और आदि कवि की जो सृष्टि है उसमें केवल लेश मात्र का अंतर है। लेश इत्युक्ते सति, लेश मतलब ला से एक ने लोक की सृष्टि की और शा से एक ने श्लोक की सृष्टि की, तो लेश मात्र का ही अंतर है। परमात्मना वेदेषु पदे पदे काव्य तत्वान्यपि निर्दिष्टानि यतो हि स एव ब्रह्मा आदिमं कविः वर्तते। वैदिकछन्दसि सर्वविधं ज्ञानं परमात्मकं प्रकाशितं। चतुर्षु वेदेषु विभिन्नशैल्यां मन्त्राः प्राप्यन्ते। वेदेषु पदे पदे अनेके मन्त्राः दरीदृश्यन्ते। प्रथमस्तावत् ऋग्वेदस्य सङ्गठनसूक्तेषु उद्बोधनशैली दरीदृश्यते। सन्दच्छध्वं संवदध्वं सम्पूर्णमनांसि जानता देवाभागं यथा भूते संजानाना उपासते। अत्र उद्बोधनं वर्तते कि यूयं मानवाः सङ्गच्छध्वं संवदध्वम्। अत्र परमात्मना मानवाः उद्बोध्यन्ते यत् युष्माभिः मिलित्वा गम्यं सहैव वक्तव्यं मनसा एकीभूय चिन्तनीयं। चतुर्षु वेदेष्वपि इत्थं प्रकारकम् उद्बोधनं बहुविधं प्राप्यते। एषा उद्बोधनशैली व्याख्यानशैली इत्यपि विद्वद्भिः निगद्यते। परिवारस्य समाजस्य दाम्पत्यजीवनस्य च कल्याणाय सुखसमृद्ध्यर्थं बहुधा वेदेषु उपदेशात्मिका शैल्या मन्त्राः निगदिताः वर्तन्ते। यथा इहैवस्तं मार्यष्टं विश्वमार्यते श्रुतं क्रीडन्तो पुत्रैर्नक्तिर्मोदमानं स्वे गृहे। इसका मतलब है कि ईश्वर की ओर से ये उपदेश है कि जो भी गृहस्थ के दंपति है वो साथ साथ रहें। अब बहुत जल्दी जल्दी तलाक होने लग जाते हैं, बहुत जल्दी डाइवोर्स दे देते हैं। तो क्रीड़ा तो पुत्र ही अपने बच्चों के साथ, अपने पोतों के साथ, अपने परपोतों के साथ क्रीडन तो पुत्र नक्ति भी स्वे एक साथ रहो, अपने घर में रहो। इतनी जल्दी तलाक लेने की जरूरत है। और हमारे आर्य परंपरा में तलाक शब्द है ही नहीं। एवं च सूर्य सावित्री सूक्ते अपरस्मिन् मंत्रे उच्यते सम्राज्ञी श्वशुरे भव सम्राज्ञी श्वशुरा भव धनान्तरे सम्राज्ञी भव सम्राज्ञी अभिदेवेषु। यहाँ पर भी उपदेश है स्त्रियों के लिए कि तुम अपने पति गृह में जाकर के महारानी की तरह रहो और जो तुम्हारी नंदे हैं उनको भी प्रसन्न करो। वैसे निरुक्त में ननद शब्द का अर्थ होता है जो कभी भी खुश नहीं हो सकती, ना नंदनी, पर यहाँ कहा गया है कि तुम स्कूल में जाकर के अपनी नंदों को भी खुश रखो। ऋग्वेदे कतिपयेषु सूक्तेषु कथात्मकशैल्याः प्रयोगः दृश्यते। एषा शैली सामान्यजनानां कृते बहुरुचिकरा, आकर्षिता, मनोहरा च इति भाति। ऋग्वेदस्य संवादसूक्तेषु एषा कथात्मका शैली दृश्यते। यथा पूर्वा उर्वशी संवादे ऋग्वेदस्य वर्तते, यमयमसूक्ते विश्वामित्र वसिष्ठ संवादे। काव्यदिशा रसप्रक्रिया दृष्ट्या च वेदेषु बहुविधाः शैलयः वर्णिताः सन्ति। साम्प्रतं कानिचिदेव उदाहरणानि मया प्रस्तुष्यते। यथा अलङ्कारशैली दृश्यते। रैर्न चित्रं सुनूर्न संवित् वनेषु जायेत मन्त्रेषु मुद्रा। अस्मिन् क्रमे वेदेषु यत्र तत्र सर्वत्र विभिन्नशैल्यां मन्त्राः प्राप्यन्ते। यथा उदात्तशैल्याम् अनेके मन्त्राः सन्ति। तत्र उल्लिखितमस्ति तद्विष्णोः परमं पदं यथा पश्यन्ति सूर्ये सदा पश्यन्ति सूर्यः विद्वामग्ने मनुदते ज्योतिर्जनाय शश्वते। अत्र गम्भीरवर्णे विषयस्य समुचितरूपेण विन्यासः वर्तते। एषा शैली उदात्तशैली इति उच्यते। एवं च उलूकयातुं शिशुलोकयातुं जहिष्वयातुं उदपूकयातुं। अत्र अनुप्रासस्य छटा दृश्यते। इस मंत्र में ये कहा गया है कि तुम उल्लू की वृत्ति को छोड़ दो,
है ना, कुकुर, श्वा, डॉग, इसकी वृत्ति को छोड़ दो, अपने वाले को ही देख के भौंकने लग जाता है। और उल्लू को रात को दिखाई नहीं देता, है ना, दिन में दिखाई नहीं देता, अंधेरे में, तो हमें तमसो माँ ज्योतिर्गमय, इसके हम लोग संवाहक हैं। इसी तरह से समित समित सुमना बोध श्रेष्ठा शुचा सुमति रास रस्वः आदेवा देवां यजकाय रसि सखा सखी सुमनस्याक्ष्यन्ति। अस्मिन् प्रयोगे श्लिष्टैः पदैः अनेकार्थाभिधानं दरिदृश्यते। तत्र शेषालङ्कारः इति उच्यते। वेदेष्वपि एवमेव प्राप्यते। एवं च दृश्यते अदितिर्द्यौरदितिरन्तरिक्षमदितिर्माता सपिता सपुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनितम्। बहु विस्तृतम् अस्ति श्लोकः, किञ्चित् किञ्चित् स्थापयिष्यामि। एवं पुरुषसूक्तस्य मन्त्रः वर्तते। ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः पद्भ्यां शूद्रो अजायत। अस्मिन् मन्त्रे रूपकालङ्कारं वयं द्रष्टुं शक्नुमः। एवं च अतिशयोक्तेः अपि उदाहरणं वेदेषु प्राप्यते। मैंने एक मंत्र का अर्थ भी लिखा है और बताया भी है कि कैसे इस शैली में ये बात होती है। अतिशयोक्ति अलंकार का मतलब तत्र लक्षणं भवति। मम्मटेन अस्य लक्षणं सर्वदा प्रोक्तं। निगीर्य अध्यवसानं तु प्रकृतस्य परेण प्रस्तुतस्य यदन्यत्वं यथा अर्थोक्तो च कल्पते। तो एवमेव तत्र वेदेषु अतिशयोक्ति अलङ्कारस्य उदाहरणं वासुपर्णा सयुजा सखाया समानं वृक्षं परिषष्वजाति तयोरन्यं पिप्पलं स्वात्वत्ति अनश्वन्नन्यो अभिचाकृष्टि। इसमें ईश्वर जीव प्रकृति तीनों जो तीन सत्ता है उसकी चर्चा है कि एक वृक्ष है जो प्रकृति का चित्रण कर रहा है, और जो वासुपर्णा जो दो सुंदर पंख वाले पक्षी हैं, एक जीव है और एक ईश्वर है। तो जीव है उस वृक्ष का फल चख रहा है, खा रहा है और आनंद ले रहा है जैसे हम लोग, और जो ईश्वर है वो साक्षी मात्र केवल देख रहा है। तो इस मंत्र में अतिशयोक्ते अलङ्कारस्यापि चित्रं दर्शयति। एवं च इन्द्रं मित्रं वरुणं दिवां प्रदोदिभ्यः सुसूक्तोनं सचरुष्मान् एकं सत्विप्रा बहुधा वदन्ति अग्निं यमं मातरिश्वानम्। मन्त्रेऽस्मिन् अलङ्कारस्य उल्लेखालङ्कारस्य उदाहरणं मन्त्रेऽस्मिन् प्राप्यते। एवं च तावत् नीचा वर्तन्त उपरि स्फुरन्ति अहस्तासः हस्तवन्तः सहन्ते दिव्याः अलङ्काराः इरणे लिप्ताः शीताः सन्ति हृदयम्। अत्र कारणाभावात् यदि कार्यत्वोक्तिः भवति तत्र भवति भावनालङ्कारः। सुबह हो गया है फिर भी वो उठ नहीं रही है, इस प्रकार का उदाहरण मिलता है। तो यहाँ पर भी है कि जिनके हाथ नहीं है उनके इतने लंबे लंबे हाथ दिखाई दे रहे हैं। अहस्तासः स्फुरन्ति, ये हाथ है नहीं फिर भी हाथ वालों की तरह ये अपनी बात करते हैं। ऐसे ही हस्तवंतम सहन्ते, जिनके हाथ है उनके साथ युद्ध में जीत रहे हैं। तो बिल्कुल विभागालंकार इस मंत्र में हम देख सकते हैं। एवं च विशेषोक्त्यलङ्कारस्यापि उदाहरणं दृश्यते। ऋग्वेदस्य अतीव प्रसिद्धतमः मन्त्रः वर्तते। उदत्वः पश्यन् न ददर्श वाचं उदत्वा शृणु न शृणोत्येनाम् उतो त्वस्मै तन्वं दिशसे जायेव पत्य उषधीः सुवासाः। मन्त्रेऽस्मिन् प्राप्तेष्वपि कारणेषु कार्यस्य अकथनं वर्तते। उदत्वः पश्यन् कि कोई तो देखता हुआ भी नहीं देखता, है ना। हम लोग जब पढ़ाते हैं अपने स्टूडेंट्स को, कई को तो पूरा नीचे से ऊपर तक समझ में आता है, कुछ लोग केवल घुटने तक उसमें स्नान कर पाते हैं, कुछ लोग कटी प्रदेश तक, और कुछ लोग पूरा अंदर डुबकी लगा करके उस शास्त्र का निमज्जन कर लेते हैं। तो बिल्कुल वेद की जो बात है वो इस साहित्य में भी परिलक्षित होता है। लोग तो व्यवहार में भी यही कहते हैं कि ये नहा करके भी सूखा हुआ सा है, मतलब उसको वो आनंद की प्राप्ति हुई ही नहीं। आचार्य मम्मटे नाते विशेषोक्ति अलंकार से लक्षण प्रोक्तम विशेषोक्ति अखंडेषु कारणेषु फलावचन। एवं च यदि वयं पश्यामः साहित्यशास्त्रज्ञैः
वेदेष्वपि प्राप्यते। अत्र मण्डूकसूत्रे यदा वयं पश्यामः तर्हि हास्यरसं तत्र प्रतीयते। कथं? संवत्सरं शशयानां ब्राह्मणा ब्रह्मचारिणः वाचं पर्जन्य चिन्तितां मण्डूका अवादिषु। यथा प्राविट्काले भवति, प्राविट्काले पृथिव्यां दर्दुरायन्ते मण्डूकाः परस्परम् इतरेतरस्य अनुकरणं कुर्वन्ति, टर् इति शब्दायन्ते। तथैव गुरुकुले बटुकाः ब्राह्मणाः व्रतचारिण्यः अपि परस्परम् इतरेतराश्रयं दृष्ट्वा तेऽपि टर् वेदमन्त्राणां निगदनं कुर्वन्ति। तर्हि अस्य अत्र हास्यजनकोऽयं प्रसङ्गः। एवमेव अक्षसूक्ते वयं करुणरसजनकमन्त्रान् द्रष्टुं शक्नुमः। अक्षसूक्ते तत्र द्यूतक्रीडाकारणात् लुण्ठितवञ्चितजनानां स्थितिः करुणरसम् उत्पादयति। रौद्ररसस्यापि उदाहरणम् एवमेव दृश्यते। तत्र उच्यते कि जो मदिरापानं कुर्वन्ति ये जनाः, तस्याः शिशवः, बालकाः, बालिकाः, तस्याः पत्नी, मातापितरौ सर्वे अपि पीडाम् अनुभवन्ति। और यः मदिरापानं करोति स्वजीवनमपि नश्यति, परिवारस्यपि नाशः करोति। एवं च अक्षसूक्ते करुणरसं तत्र प्राप्यते। एवं च इन्द्रवृत्रस्य दोभतः सानुं वज्रेण पीडितः अभिकाम्या वज्रिन्हते अपः समर्याय चोदयन् अर्चन् मनुस्वरात्। अत्र रौद्ररसस्य चित्रं दरीदृश्यते कि सूर्यः रश्मिभिः मेघजलम् आक्रम्य मेघशिखरान् छिनत्ति। सूर्यरश्मिभिः तथैव राजा स्वराज्ञं रक्षन् स्वशत्रून् पराजय्य सेनां प्रेरयन् क्रुद्धशत्रुबलान् सर्वथा निहन्ति। यथा सूर्यरश्मिभिः सूर्यः निहन्ति तथा च वर्षा भवति। एवं च आशुशिशानो वृषोणभीर्नो धनागनो क्षोभणशर्षणीनां सक्रन्दना अनिमिषः एकवीरः शतं जेना अजयत् साकनिकुलः। अत्र इन्द्रदेवता वर्तते और वीररसस्य उदाहरणं वर्तते, मन्त्रे परिलक्ष्यते। बहुविधाः मन्त्राः अत्र वर्णिताः। बीभत्सरसस्य, अद्भुतरसस्य उदाहरणं मया अत्र दत्तमस्ति। एवं च अहम् अत्र वक्तुं शक्नोमि कि वेदेषु काव्यस्य अङ्गानि सर्वाणि तत्त्वानि यदि मूलरूपेण बीजभावेन वर्णितानि निर्दिष्टानि वर्तन्ते, आवश्यकता वर्तते केवलं अध्ययनस्य, अध्यापनस्य, किञ्च गभीरतया शोधदृष्ट्या गवेषणस्य। यो हि पाठकः यं कामयमानः वेदस्य ज्ञानसमुद्रे निमज्जति प्रविशति, स तं आपूर्यमाणः प्राप्तकामश्च बहिर्निस्सरति। अपरश्च ये अन्ये जनाः सन्ति, ते तु मुक्तां परित्यज्य विभर्ति पूजावते स्वीयते। तर्हि अन्यः पन्थः विद्यते यदाय वेद वयं वैदिकाः, अस्माकं धारा अपि वेदधारा वर्तते। तर्हि नमो मम अध्यक्षो